ओम श्रीदेव्याधर्वशीर्षा ओम सर्वे वै देवा देवीमुपतस्तो काशित्वं महादेवीति सा ब्रवीत् अहं ब्रह्मस्वरूपिणी मत्तः प्रकृतिपुरुषात्मकं जगत् शून्यं च अहमानन्दानन्दो अहं विज्ञानाविज्ञाने अहं ब्रह्मा ब्रह्मणि वेदितव्ये अहं पञ्चभूतान्यपञ्चभूतानि अहमखिलं जगत् वेदोऽहमवेदोऽहं विद्याहमविद्याहम् अजाहमनजाहम् अधश्चोर्वं चतुर्यक्षाहम् अहं रुद्रेभिर्वसुभिश्चरामि अहमादित्यैर्विश्वदेवैः अहं मित्रावरुणावो विवर्मि अहमिन्द्राग्नि अहमश्विनावो अहं सोमं तुष्टारं भूषणं भगं ददामि अहं ददामि द्रविणं हविष्मते सुप्राप्ये यजमानाय सुन्वते अहं राष्ट्रे संगमने वसूनां चिकितुषे कर्तमादिक्यानाम् अहं सुवे पितरमस्य मूर्धनमं योनिजप्सन्तः समुद्रे य एवं वेद स शोकं तरति नमस्ते अस्तु भगवते मातरस्मान् पाहि सर्वतः सै साष्टौ वसवः सै सैकार्तरुद्राः सैसा विश्वेदेवाः सोमपा असोमपाश्च सैसा यातुधाना असुरा रक्षांसि पिशाचा यक्षाः सिद्धाः सैसा सत्वरस्तमांसि सैसा ब्रह्म विष्णुरुद्ररूपिणी सैसा प्रजापतीन्द्रवनवः सैसा ग्रहनक्षत्रज्योतिंसि कलाकाष्ठादिकालरूपिणी कामः प्रणोमि नित्यं पापापहारिणीं देवीं भुक्तिमुक्तिप्रदायिनीम् अनन्तां विजयां शुद्धां शरण्यां शिवदां शिवां वेदीकारसंयुक्तं वेदिहोत्रसमन्वितम् अर्धेन्दुरसतं देव्या बीजं सर्वार्थसाधकम् एवमेकाक्षरं ब्रह्मा इतया शुद्धचेतसः ध्यायन्ति परमानन्दमया ज्ञानाम्बुराशयः वाङ्माया ब्रह्मसोस्तस्मात् षष्ठं वक्रसमन्वितं सूर्यो माम श्रोत्रबिन्दो संयुक्तष्टातरीयकः नारायणेन सम्मिश्रो वायुस्तादरयुक्तः विच्छेन वर्णपूर्णः स्यात् महदानन्ददायकः हृत्पुण्डरीकमध्यस्थां प्रातः सूर्यसमप्रभां पाशाङ्कुशधरां सौम्यां वरदाभयहस्तकां त्रिनेत्रां रक्तभसनां भक्तकामदुगां भजे नमामि त्वां महादेवीं महाभयविनाशिनीं महादुर्गप्रशमनीं महाकारुण्यरूपिणीं यस्याः स्वरूपं ब्रह्मादयो न जानन्ति तस्मादुच्यते अज्ञेया यस्या अन्तो न लभ्यते तस्मादुच्यते अनन्ता यस्या लक्ष्यं नोपलक्ष्यते तस्मादुच्यते अलक्ष्या यस्या जनं नोपलभ्यते तस्मादुच्यते अजा एकैव सर्वत्र वर्तते तस्मादुच्यते